नमो भगवते वासुदेवाय। पञ्चमस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच प्रियव्रतो भागवत आत्मा रामकथं मुने गृहे रमदयन्मूलः कर्मबन्धः पराभवः न नूनं मुक्तसङ्गानां तादृशानां द्विजर्षभ गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति महदां खलु विप्रर्षे उत्तमश्लोकपादयोः छाया निर्वृतचित्तानां न कुटुम्बे स्पृहामतिः संशयोऽयं महान् ब्रह्मन् दारागारसुधादिषु सक्तस्य यत्सिद्धिरभूत् कृष्णे च मदिरच्युता। श्रीशुक उवाच बाणमुक्तं भगवत उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आविशेषितचेतसो भागवतः परमहंसदयतकथां किञ्चिदन्तराय विहितां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ति यर्हि वावहराजन् स राजपुत्र प्रियव्रत परमभागवतो नारदस्य चरणोपसेवया अञ्जसावगतः परमार्थसतत्तो ब्रह्मसत्रेण दीक्षिक्ष्यमाणो अवनिलल परिपालनाय आङ्नादप्रवरगुणगणैकान्तभाजनतया स्वप्रीतोपामन्त्रितो भगवति वासुदेव एव अव्यवधानसमाधियोगेन समावेशित सकलकारक्रियाकलापो नैव अभ्यनन्द यद्यपि तदत् प्रत्याज्ञातव्यं तदधिकरण आत्मनो अस्यस्मादस्ततोऽपि पराभवम् अन्वीक्षमाणः अतः भगवान् अधिदेव एतस्य गुणर्विसर्गस्य परिभ्रमणा अनुध्यान व्यवसित सकल जगदभिप्राय आत्मयोनिः अखिल निगम निजगण परिवेष्टित स्वभवनादवतातार स तत्र तत्र गगनतल उडुपतिरिव विमान आवलिभिरनुपधममर परिवृढैरभिपूज्यमानः फदि फदि च वरूधशः सिद्धगन्धर्वसाध्यचारणमुनिगणैरुपगीयमानो गन्धमादनद्रोणीम् अवभासयन्नुपससर्प तत्र हवा एनं देवर्षिर्हंसयानेन पितरं भगवन्तं हिरण्यगर्भम् उपलभमान सहसैवोधायार्हणेन सह पिता पुत्राभ्य अवहिताञ्जलिरुपतस्थे भगवानपि भारत तदुपनीतार्हण सूक्तवाकेन् अतितरामुम् उदितगुणगणावतारसुजय प्रियव्रतम् अधिपुरुषस्तं सदयः सावलोक इति होवाच। श्रीभगवानुवाच निबोधता ते मृदं ब्रवीमि आयुस्सीतुं देवमहर्ष्य प्रमेयं वयं भवस्ते तद एष महिर्षिर्वहाम सर्वे विवशायस्य दिष्टम् न तस्य कश्चित् तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मै परदस्वतो वा कृतं विहन्तुं तनुभृद्विभूयात् भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सभाभयाय सुखाय दुःखाय च देहयोगम् अव्यक्तमिष्टं जनदाङ्गदत्ते यद्वाचितन्त्यां गुणकर्मधामभिः सदुस्तरैर्वत्स वयं सुयोजिताः सर्वे वकामो बलिमीश्वराय
प्रोतानसीव द्विपते च दुष्पदः ईशाभिसृष्टं ह्यवरुन्महेङ्गः दुःखं सुगं वा गुणकर्मसङ्गात् आस्थाय तत्तत् मदयन्दुङ्गनाथ चक्षुष्टमान्धा इव नीयमानाः मुक्तोऽपि तावद् बिभृदायस्त्वदेकम् आरब्धमश्नन्न विमानशून्यः यदानुभूतं प्रतियादनिद्रः किं त्वन्यदेकाय गुणानव्यङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्यात् यदः स आस्ते सखशष्टवात्नः जितेन्द्रियस्यात्मरते बुधस्य गृहाश्रमः किं नु करोत्यवद्यम् यषट्सप्तान् विजिगीषमाणो गृहेषु निर्विश्य यदेदपूर्वम् अत्येदि दुर्गाश्रित ऊर्जितारीन् क्षीणेषु कामं विचरेद्विपश्चित् त्वं त्वज्जनादङ्क्रि सरोजकोश दुर्गाश्रितो निर्जितषट्सपत्नः भुङ्क्ष्वेह भोगान् पुरुषादिदिष्टान् विमुक्तसङ्गप्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतस्त्रीभुवनगुरोः अनुशासनम् आत्मनो लघुतया अवनदशिरोधरो भाडमिति स बहुमानमुवाक भगवानपि मनुना यदावदुल्कल्पितापचितिः प्रियव्रतनारदयोर्विषमम् अभिसमीक्षमाणयोर् आत्मा समवस्थानम् अवाङ्मनसं शय्यम् अव्यवहृतं प्रवर्तयन्नगमत् मनुरभिवरेणैवं प्रतिसन्दितमनोरथः सुरर्षवरान् अनुमतेन आत्मजम् अखिलधरामण्डलस्थितिगुप्तय आस्थाप्य स्वयम् अधिविषं विषय विषजलाशयाशाय उपरराम इतिह वावस जगति पतिरीश्वरेच्छया अधिनिवेशितकर्माधिकारो अखिल जगद्बन्ध ध्वंसन परानुभावस्य भगवति आदिपुरुषस्याङ्घ्रियुगलानवरत ध्यानानुभावेन परिरन्तितकाषायशय अवधात अपि मानवर्धनो महतां महीतलमनुशशास अदच्च दुहितरं प्रजापतेर्विश्वकर्मण उपयेमे बहिर्ष्मतीं नाम तस्यामुह वाव आत्मजान् आत्मसमानशीलगुणकर्मरूपवीर्योदारान् दश भावयां बभूव कन्यां च यवीयसीं ऊर्जसत्वतीं नाम आग्नेयीं इन्द्रदज्विहं यज्ञबाहु महावीर हिरण्यरेत आकृतपृष्ठ सवन मेधादिति वीतिहोत्र कवय इति सर्व एवाग्निनामानः एतासां कविर्महावीरः सवन इति त्रय आसन् ऊर्ध्वरे ततस्त आत्मविद्ययाम् अर्भभावात् आरभ्य कृतपरिचया पारमहंस्य एवाश्रमभजन् तस्मिन्नु हवा उपशमलीला परमर्शय सकलजीवनिकायावासस्य भगवतो वासुदेवस्य भीतानां शरणभूतस्य श्रीमच्चरणाविन्द अविरतस्मराम् अविगलित परमभक्तियोगानुभावेन परिभावित अन्तर्हृदयादिगते भगवती सर्वेषां भूतानाम् आत्मभूते प्रत्यगात्मन्ये आत्मनस्तादात्म्यम् अविशेषेण समीयुः अन्यस्यामभिजायायां त्रयपुत्रा आसन्नुत्तमस्तामसो ऐरवत इति मन्वन्तराधिपतयः एवम् उपशमायनेषु स्वतनयेष्वद जगति पतिर्जगदिर् अर्भुजध्यान्येकादश परिवत्सराणाम् अव्याहत अखिल पुरुषकार सार साम्प्रदोर्दण्ड युगलापीडित
मौर्वी गुणस्तनिद विरमिद धर्मपत्नीपक्षो बहिष्कत्याश्चानुदिनम् एदमानप्रमोद प्रसरणय यौषिण्यवीरीडा प्रमुषिद हासावलोकरुचिरक्ष्वेजादिभिः पराभूयमान विवेक इव अनवबुध्यमान इव महामना बुभुजे द्यावदभासयति सुरगिरिमनुपरिक्रामन् भगवान् आदित्यो वसुदादलम् अभेदैव प्रतिपद्यर्थेन अवचायति तदा हि भगवत् उपासनोपचिताति पुरुषप्रभावस्तम् अभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमभिदिनं करिष्यामीति सप्तकृत्वस्तरणमवनु पर्यक्रामद्वितीय इव पदङ्गः एवा उह तद्रथचरणने इकृत परिखादास्ते सप्त सिन्धव आसन् यत एव कृता सप्त भुवो द्वीपाः जम्बूष्प्ललक्षश्लाकी कुश क्रौञ्जशाग पुष्कर सञ्जास्तेषां परिमाणां पूर्वस्मादुत्तर उत्तरो यथासङ्ख्यं द्विगुणामानेन बहि समन्दद उपक्लुप्ताः क्षारोदेशुरसोद सुरोद कृदोद क्षीरोद दधिमन्दोद शुदोदा सप्त जलदय सप्तदीपरखिला इव्याभ्यान्तरद्वीपसमाना एकैकस्येन यथानुपूर्वं सप्तस्वपि बहिर्द्वीपेषु पृथक्परित उपक्लिप्तास्तेषु जम्बाद्विषु बहिर्ष्मपि पतिरनुं व्रतान आत्मजान अग्निध्रे जग्मजिह्वा यज्ञबाहुर्हिरण्यरेतो कृतपृष्ठमेधा दिदिवीति होत्रसंजान् यदा सङ्ख्येन कैककस्मिन् एकगाधिपतिं विधते दुःखितरं चोर्जस्वतीं नामोशसने प्रायस्य मासीनदेत् देवयानी नाम काव्यसुतां नैवं विद पुष्करार उरुक्रमस्य पुंसां तङ्कृस्रजाचिदषड्गुणानां चित्रं विदूर विगतः सकृदादतीत यन्नामधेयमधुना स जहादिबन्धं स एवमचि परिमितबलपराक्रम एकदातु देवर्षि चरणानुशयनानुपतित गुणविसर्गसङ्घर्षगेण निर्वृत मिवात्मनां मन्यमान आत्मनिर्वेद इदमाह आहो अस्वाद्वनुष्ठितं यदभिनिवेशित अहमिन्द्रियैर्वं विद्यारचित विषम विषायान्तकूपे तद् अमलमुष्या वनिताया विनोदमृगं मां दिग्दिगिति गर्हयाञ्चकार परदेवता प्रसादादिगत आत्मप्रत्यवमर्शेन अनुप्रवृत्तेभ्य पुत्रेभ्य इमां यदादायं विभज्य भुक्तमोगां च महिषीं मृदकमिव सह महाविभूतिमहपाय स्वयं निहितनिर्वेदो हृदि गृहीत हरिविहारानुभावो भगवतो नारदस्य पदवीं पुनरेवानुससार तस्य वा एतश्लोकाः प्रियव्रतकृतं कर्म को नु कुर्याद्विनेश्वरं यो नेमिनिकनैकरोच छायां खनन् सप्तवारिधीन् भूस्तं स्थानं कृतं येन सरिद्गिरिवदानिभिः सीमा च भूतनिर्वृत्यै द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोजकं यश्चक्रे निरयौपम्यं पुरुषानुजनप्रियः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतविजये प्रथमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।